नमस्कारः। पुनस्मारणसत्रे भवतां सर्वेषां पुनरेकवारं हार्दं स्वागतम्। अद्य वयं वर्तमानकालं स्मरामः। तत्पूर्वं शब्दानां प्रथमाविभक्तिमेकवारं स्मरामः। वयं जानीमः यत् संस्कृतभाषायां त्रीणि वचनानि भवन्ति: एकवचनं, द्विवचनं, बहुवचनं च। अकारान्तपुल्लिङ्गशब्दानां गायकः, गायकौ, गायकाः इति प्रथमा विभक्तिः। विद्यालयः, विद्यालयौ, विद्यालयाः। आकारान्तस्त्रीलिङ्गशब्दानां गायिका, गायिके, गायिकाः। कपाटिका, कपाटिके, कपाटिकाः इति प्रथमा विभक्तिः। ईकारान्तस्त्रीलिङ्गशब्दानां घटी, घट्यौ, घट्यः। नारी, नार्यौ, नार्यः इति प्रथमा विभक्तिः। तथैव नपुंसकलिङ्गशब्दानां मन्दिरं, मन्दिरे, मन्दिराणि। पुष्पं, पुष्पे, पुष्पाणि। फलं, फले, फलानि। एवं रीत्या प्रथमा विभक्तिं वयं पूर्वं दृष्टवन्तः। इदानीम् एकवारं वर्तमानकालं पश्यामः। युवकः गच्छति। कः गच्छति? युवकः गच्छति। युवकौ गच्छतः। कौ गच्छतः? युवकौ गच्छतः। युवकाः गच्छन्ति। के गच्छन्ति? युवकाः गच्छन्ति। महिला गच्छति। का गच्छति? महिला गच्छति। महिले गच्छतः। के गच्छतः? महिले गच्छतः। काः गच्छन्ति? महिलाः गच्छन्ति। युवती गच्छति। का गच्छति? युवती गच्छति। के गच्छतः? युवत्यौ गच्छतः। काः गच्छन्ति? युवत्यः गच्छन्ति। नपुंसकलिङ्गे किं गच्छति? यानं गच्छति। के गच्छतः? याने गच्छतः। कानि गच्छन्ति? यानानि गच्छन्ति। अर्थात् गच्छति, गच्छतः, गच्छन्ति। पठति, पठतः, पठन्ति। एवं प्रकारेण प्रथमपुरुषे क्रियापदानि भवन्ति। इदानीं प्रथमपुरुषे के कर्तारः? अर्थात् अहं, त्वम् एतौ द्वौ शब्दौ त्यक्त्वा अन्ये सर्वेपि शब्दाः वयं प्रथमपुरुषे स्वीकुर्मः। गायकः, नायकः, नटी, नर्तकी, यानं, सः, एषः, तत्, फलं, मन्दिरं, पर्णानि इत्यादयः बहवः शब्दाः सन्ति यान् वयं प्रथमपुरुषे स्वीकुर्मः। इदानीं सर्वनामशब्दानां किञ्चित् वर्तमानकालः कीदृशः इति पश्यामः। सः गच्छति। कः गच्छति? सः बालकः गच्छति अथवा एषः बालकः गच्छति। कौ गच्छतः? तौ बालकौ गच्छतः अथवा एतौ बालकौ गच्छतः। के गच्छन्ति? ते बालकाः गच्छन्ति अथवा एते बालकाः गच्छन्ति। स्त्रीलिङ्गे सा गच्छति। का गच्छति? सा शिक्षिका गच्छति अथवा एषा शिक्षिका गच्छति। के गच्छतः? ते शिक्षिके गच्छतः अथवा एते शिक्षिके गच्छतः। काः गच्छन्ति?
ताः शिक्षिकाः गच्छन्ति अथवा एताः शिक्षिकाः गच्छन्ति। पुनः ईकारान्त स्त्रीलिङ्गशब्दानां कृते अपि सा ते ताः एषा एते एताः इत्येव वयं सर्वनामशब्दान् स्वीकुर्मः। उदाहरणार्थं का गच्छति, नटी गच्छति अथवा सा नटी गच्छति अथवा एषा नटी गच्छति। के गच्छतः, ते नट्यौ गच्छतः अथवा एते नट्यौ गच्छतः। काः गच्छन्ति, ताः नट्यः गच्छन्ति अथवा एताः नट्यः गच्छन्ति। किं गच्छति नपुंसकलिङ्गे, तत् यानं गच्छति अथवा एतत् यानं गच्छति। के गच्छतः, ते याने गच्छतः अथवा एते याने गच्छतः। कानि गच्छन्ति, तानि यानानि गच्छन्ति अथवा एतानि यानानि गच्छन्ति। एवं प्रकारेण कः कौ के, का के काः, किं के कानि इति प्रश्नानां कृते वयं सः एषः शिक्षकः गायकः इत्यादीनि उत्तराणि दातुं शक्नुमः। तैः सह क्रियापदयोजने वयं वर्तमानकाले गच्छति, पठति, लिखति, हसति, गायति एतादृशानि क्रियापदानि योजयामः। अत्र एकवारम् अवलोकयन्तु। अस्तु, बालकः, बालिका, युवती, मित्रं, यानं, शिक्षकः, नायकः, गायकः, पावकः, महिला, भगिनी एते सर्वेपि शब्दाः प्रथमपुरुषे भवन्ति। तर्हि कः लिखति, बालकः लिखति, बालकौ लिखतः, बालकाः लिखन्ति। बालिका क्रीडति, बालिके क्रीडतः, बालिकाः क्रीडन्ति। युवती नयति, युवत्यौ नयतः, युवत्यः नयन्ति। मित्रं हसति, मित्रे हसतः, मित्राणि हसन्ति। एवं प्रकारेण वयं प्रथमपुरुषे क्रियापदानि रचयामः। इदानीं वर्तमानकाले मध्यमपुरुषः अपि अस्ति। क्षम्यतां, तत्पूर्वं सर्वनामशब्दानां पुनरेकवारम् अवलोकनं कुर्मः। कः गच्छति, सः गच्छति, तौ गच्छतः, ते गच्छन्ति। तथैव एषः लिखति, एतौ लिखतः, एते लिखन्ति। सा क्रीडति, ते क्रीडतः, ताः क्रीडन्ति। एषा महिला नयति, एते महिले नयतः, एताः महिलाः नयन्ति। तत् मित्रं हसति, ते मित्रे हसतः, तानि मित्राणि हसन्ति। सः बालकः पिबति, तौ बालकौ पिबतः, ते बालकाः पिबन्ति। एवं प्रकारेण प्रथमपुरुषे सर्वनामशब्दानाम् आधारेण वयं वाक्यानि रचयितुं शक्नुमः। इदानीं वर्तमानकाले मध्यमपुरुषः अपि अस्ति। मध्यमपुरुषे केवलं त्वं शब्दस्य रूपाणि भवन्ति। अर्थात् त्वं, युवां, यूयम्। त्वं लिखसि, युवां लिखतः, यूयं लिखथ। त्वं क्रीडसि, युवां क्रीडथः, यूयं क्रीडथ। त्वं नयसि, युवां नयथः, यूयं नयथ। त्वं हससि, युवां हसथः, यूयं हसथ। एवं प्रकारेण मध्यमपुरुषे क्रियापदानि चलन्ति।
अस्तु, इदानीम् उत्तमपुरुषम् अवलोकयामः। उत्तमपुरुषे अहं शब्दस्य रूपाणि सन्ति। अहम्, आवां, वयम्। अहं लिखामि, आवां लिखावः, वयं लिखामः। अहं हसामि, आवां हसावः, वयं हसामः। अहं धरामि, आवां धरावः, वयं धरामः। अहं गायामि, आवां गायावः, वयं गायामः। एवं प्रकारेण प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः वर्तमानकाले। कानिचन क्रियापदानि पश्यामः। क्रियापदानां रूपाणि पश्यामः। यथा पूर्वं दृष्टवन्तः, संस्कृतभाषायां लकारेषु 3 वचनानि सन्ति, 3 पुरुषाः सन्ति। उत्तमपुरुषे अहं शब्दरूपाणि चलन्ति, अर्थात् अहम्, आवां, वयम्। मध्यमपुरुषे त्वं शब्दरूपाणि, अर्थात् त्वं, युवां, यूयम्। प्रथमपुरुषे मां, त्वां च त्यक्त्वा अन्ये सर्वे प्रथमपुरुषे वयं स्वीकुर्मः। अर्थात् छात्रः लिखति, छात्रौ लिखतः, छात्राः लिखन्ति। अथवा छात्रा लिखति, छात्रे लिखतः, छात्राः लिखन्ति। मध्यमपुरुषे त्वं लिखसि, युवां लिखतः, यूयं लिखथ। अहं लिखामि, आवां लिखावः, वयं लिखामः। इदानीं पठति, पठधातुं पश्यामः। शिक्षकः पठति, शिक्षकौ पठतः, शिक्षकाः पठन्ति। अथवा शिक्षिका पठति, शिक्षिके पठतः, शिक्षिकाः पठन्ति। त्वं पठसि, युवां पठथः, यूयं पठथ। अहं पठामि, आवां पठावः, वयं पठामः। गायति, कः गायति? गायकः गायति, गायकौ गायतः, गायकाः गायन्ति। अथवा स्त्रीलिङ्गे गायिका गायति, गायिके गायतः, गायिकाः गायन्ति। त्वं गायसि, युवां गायथः, यूयं गायथ। अहं गायामि, आवां गायावः, वयं गायामः। गच्छति, सः गच्छति अथवा सा गच्छति। तौ गच्छतः अथवा ते गच्छतः। ते गच्छन्ति अथवा ताः गच्छन्ति। अर्थात् सः बालकः गच्छति, तौ बालकौ गच्छतः, ते बालकाः गच्छन्ति। यदि स्त्रीलिङ्गे सा नर्तकी गच्छति, ते नर्तक्यौ गच्छतः, ताः नर्तक्यः गच्छन्ति। मध्यमपुरुषे त्वं शब्दः, तर्हि त्वं गच्छसि, युवां गच्छथः, यूयं गच्छथ। उत्तमपुरुषे अहं गच्छामि, आवां गच्छावः, वयं गच्छामः। एवं प्रकारेण वर्तमानकाले प्रथमपुरुषे, मध्यमपुरुषे, उत्तमपुरुषे च रूपाणि भवन्ति। धन्यवादः। पुनर्मिलामः।